श्रिञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सुश्च मे क्षीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे ॐ भगवते रुद्राय नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तधन्वने बाहुभ्यामुदते नमः यात इष शिवतमा शिवं बभूवते तनुः शिवा शरव्या यातवतया नो रुद्रमुडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजागजीः गिरिशन्तहस्ते विहर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मगुं सुमना असत् अद्य वोचदधिभक्ताः प्रथमो देव्योऽभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असूयस्ताम्रो अरुण उत बभ्रुस्सुमङ्गलः रुद्रा अभितो दिक्षुश्रुताः सहस्रशो वैशाखं हेडीमहे असव्यो वसर्पतिनीलग्रीवो विलोहितः कुतैनं गोपा अदृशन्नदृशन्नुदहार्यः कुतैनं विश्वाभूतदृष्टो मृडयाजिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्योऽकरं नमः प्रमुञ्च धन्वनश्वमुभयोरात्मयोज्याम् हस्त इषवः पराता भगवो वप अवदत्यतनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन्तनः कपर्दिनो विशल्बाणभागम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतन्मे दृष्टमहस्ते बभूवते तनो तयास्मान् विश्वतस्मयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातता कृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो येतिरस्मान् अधो य इषुधिस्तवारे अस्मिन् निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये सस्पिञ्जराय त्रिशीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये केशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय सन्ध्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वा कृतायौषधीनां पतये नमो उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय यथा सत्त्वनां पतये नमः नायुनिव्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिम्
तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्रकाभिभ्यो जिघागुंसभ्यो नमो नमो सिमभ्यो नक्तञ्चरभ्य प्रकृन्तानां पतये नमो नमः गिरिचराय कुलञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चभ्यो विसृजद्भ्यश्च वो नमो नमो स्यद्भ्यो विद्यद्भ्यश्च वो नमो आशीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगोहतेभ्यश्च वो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः इषुभ्यो वो नमो नमो मृगजिभ्यः श्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठ नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्ष शतधन्वने च नमो गिरिशाय च शिविविष्ट नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षि नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आचले च शीघ्र्याय च शीभ्याय च नमः ऊर्ध्याय च वस्तन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय बुद्धियाय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्य नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च त्वमृषाय च नमो दूताय च निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेशायुधिने च नमः स्वायुधाय च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाट्याय च ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेध्याय च विद्युत्य नम ईध्र्याय च दप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुकाय च सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वध दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्कार नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ठ्याय च नमः श्रीगत्याय च
नम हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुरस्तत् नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्य नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय नमः सुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय नम ऊर्व्याय च शूर्व्याय च नमः पर्ण्याय च पर्णसद्याय च नमोपगुरमाणायाभिघ्नते च नमःखिदते च प्रखिदते च भ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आनीवत्केभ्यः ग्रापे अन्धसस्पते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोमो येषां किञ्चनाममत् याते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तपसे कभर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्तु क्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मनुरायजे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिच देव ब्रोत्यधा जनः शर्म यच्छद्विपरुहाः स्तुहि श्रुतङ्गर्तहृदञ्जुवानं मृगन्न भीमपात्रमुग्राम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपपन्तु सेनाः हरिणो रुद्रस्य हेतिर्वृणक्तु परित्वेटस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तमश्वमेध्वस्तोकायतनयाय मृडय मेढुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागैः विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निपपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः मीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् एषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्च दिगण्ठाः सर्वाधः क्षमाचराः नीलग्रीवाश्च दिगण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाचः प्रवर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षय ऐलवृधाय व्युधः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः य एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि द्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवेशामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रदीचीर्दशोदीचीर्दशोर्ध्वा स्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णु यश्च नो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय तमोष्टुः यस्वतिस्वधन्वा यो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे सौ मनसाय रुद्रं नमोभिर्देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुतं पाशामृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरशिरुद्रो मा विशान्तकः केनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ओम शांति शांति शांतिः अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे दुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ओजश्च मे सहश्च आयुश्च मे जरा आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे तानि च मे परोगंसि च शरीराणि च मे ज्येष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च हेमा च मे महिमा च मे वरिमा च प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे धनं च मे वशिश्च मे त्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् सुखं च मे सुपदं च मरुद्धं च मरुद्धिश्च मे गुप्तं च मे गुप्तिश्च मे मतिश्च सुमतिश्च मे शिञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे भगश्च मे द्रविणञ्च मे यन्ता धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्वञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे कृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनं सोषा च मे सुदिनञ्च मे ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्धिश्च मे शपेदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च औद्भिद्य रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे पूयवाश्च मेऽन्नञ्च मे क्षुश्च मे व्रेहयश्च मे जवाश्च मे माशाश्च मे चिराश्च उद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुरा प्रियङ्गवश्च मेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे शेषं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च वीरुधश्च म औषधयश्च मे गिट्टपच्चं च मे गिट्टपच्चं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे
अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे आगोंशश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च म उपागोंशश्च मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च म आग्र्यणश्च मे वैश्वदेवश्च ध्रुवश्च मे वैश्वानरश्च म अर्धग्रहाश्च मे दिग्राह्याश्च इन्द्राग्नश्च मे वैश्वदेवश्च मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च औष्णश्च मे पात्नीवतश्च मे हारियोग्यश्च मे युत्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे श्वरवश्च म उपरवाश्च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृश्च म आधपनीयश्च म आग्नेध्रं हविर्धानं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पतिताश्च मे बभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च यज्ञेन कल्पं तावृक्च मे साम च मे स्तोमश्च मे यदुश्च मे दीक्षा तपश्च म अतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाक्य मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च त्रिवत्सा च मे तुर्यवाक्य मे तुर्यौही च मे पष्टवाक्य मे पष्टौही च म उक्षा च मे वशा च मर्गभच्च मे वेहच्च मे नड्भाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन मपानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां दुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग् यज्ञेन कल्पतामात्मा यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टचत्वारिंशश्च मे वाजश्च प्रथमश्च यश्चतुश्चतुश्च मूर्ध यष्णियश्चान्द्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च शिवहोर्मनुर्यज्ञनिर्बृहस्पतिरुक्था मदानि सगुंषि सद्विश्वे देवा सूक्तवाचः पृथिवीमा धर्मामाहि गुंष्ये मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमते देवेभ्यो वाचमुद्यासगुंसुश्रोषेण्याम् मनुष्येभ्यस्तन्मा देवा अवन्तु शोभाय पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा
अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनान शने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भो विमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिः सप्त समिधः कृताः देवा यज्ञम् तन्वानाः अबध्नन् पुरुषं पशुम् तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषधाज्यं पशुगुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् तिरस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः रावोह जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः अतिधाव्यकल्पयन् मुखं किमस्य तौ बाहुरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुरादिन्यः कृतः पूर्वोदरस्य यद्वैश्यः तद्भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोधः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् ब्राह्मणो विद्यात् तस्य देवा अशन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम्
इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवातो गायत्रयायतीयो विश्वानि नो दुर्गायातवेदस्मि भगवतानामादिदेवी अग्ने अग्निवन्दनभवान् प्रथमाजिदकं सहमानमुग्रमग्निनोहुवेम परमात् सरस्वतात् तमपरिषदति दुर्गाणि विश्वाक्षादेवोऽधिदुरितात्यग्निः प्रत्नोषि गमेभ्यो अध्वरेण सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीं लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि दुर्गे प्रचोदयात् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवत् तद्वक्तारमवत् अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं प्रथमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमः पार्वतीपतये हर हर महादेव।